नमस्कार प्यारे भक्तों, स्वागत है आपका आज हमारे इस YouTube channel पर, जहां पर हम आपको धार्मिक और आध्यात्मिक ज्ञान से जोड़ते हैं। प्यारे भक्तों, आज का यह वीडियो उन सभी के लिए है जो अपने जीवन में धन, शांति और समृद्धि चाहते हैं। क्या आप जानते हैं कि शनिदेव, जिन्हें न्याय और कर्मफल के देवता माना जाता है, उनकी कृपा से जीवन की सारी बाधाएं दूर हो जाती हैं। लेकिन शनिदेव को प्रसन्न करना तभी संभव हो जाता है जब उनके मंत्रों का हम सही से उच्चारण और विधि का पालन करते हैं। प्यारे भक्तों, आज हम आपको बताएंगे शनिदेव के सबसे प्रभावशाली मंत्र का, जिसका उच्चारण करके आप इन सभी परेशानियों से छुटकारा पा सकते हैं, आपके जीवन में धन, सफलता और खुशहाली ला सकते हैं। प्यारे भक्तों, यह मंत्र बहुत ही चमत्कारिक और प्रभावशाली मंत्र है। इस मंत्र को आप कम से कम 21 बार अवश्य सुनें ताकि आपको इस मंत्र का संपूर्ण लाभ प्राप्त हो सके। साथ ही वीडियो के कमेंट बॉक्स में जय शनिदेव अवश्य लिखें ताकि आपको शनिदेव की विशेष कृपा प्राप्त हो सके, और वीडियो को छोटा सा लाइक और चैनल को सब्सक्राइब जरूर करें। तो भक्तों, चलिए सुनते हैं भगवान शनिदेव का वह चमत्कारिक मंत्र। ओम प्रां प्रीं प्रौं छः शनेश्वराय नमः। ओम प्रां प्रीं प्रौं छः शनेश्वराय नमः। ओम प्रां प्रीं प्रौं सः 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 शनेश्वराय नमः। ओम प्रां प्रीं प्रौं छः शनेश्वराय नमः। ओम प्रां प्रीं प्रौं छः शनेश्वराय नमः। ओम प्रां प्रीं प्रौं सः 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 शनेश्वराय नमः। ॐ प्रां प्रीं प्रौं च।